नमो नमः। अहमस्मि डॉक्टर जनार्दन भोई, सहायक आचार्य संस्कृत विभाग, ओडिशा राज्य मुक्त विश्वविद्यालय। अद्य वयं वैदिक लैंग्वेज एंड लिटरेचर इति विषयस्य ईशावास्योपनिषत् इति पठामः। कोर्स कोड भवति PSK 101। तर्हि सर्वादौ उपनिषदस्य परिचयं जानीमः। उपनिषद इति शब्द उपसर्गपूर्वक नि धातोः सत् प्रत्यये उपनिषद शब्दस्य उत्पत्तिः जायते। उपनिषद इति विषये संस्कृत वाङ्मये 108 इति उपनिषद दृश्यते। तेषु प्रमुखाः दशोपनिषद उपरि शंकराचार्येण भाष्याणि रचितानि सन्ति। यथा तेन उक्तम् ईशः केन कठः प्रश्नो मुण्डको माण्डुक्य एव च तैत्तरीयो अथ ऐत्तरीयो छान्दोग्यश्च बृहदारण्यकः। अत्र अस्मिन् पाठे वयम् ईशावास्योपनिषदस्य चर्चां कुर्मः। तस्य ईशावास्योपनिषदः शुक्लयजुर्वेदस्य शाखा माध्यन्दिनशाखा वायसनीयशाखायाम् अन्ते 40 अध्याये वर्तते। अस्य उपनिषदे 18 मंत्राः सन्ति। तत् ईश्वरस्य सर्वव्यापकत्वम् अस्मिन् उपनिषदे वर्णिताः सन्ति। अस्य उपनिषदस्य प्रथम मंत्रे त्यागस्य उपदेशः वर्णनं वर्तते। तत् यथा ईशावास्य इदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जिथा मा गृधः कस्यचित् धनम्। अत्र अस्मिन् मंत्रे जगत् ईश्वरावासितम् अर्थात सर्वस्मिन् जगते ईश्वर व्याप्तिं वर्तते। अतः त्यागेन एव भोगः न लोभेन। अस्य मंत्रस्य अयम् आशयः वर्तते यत् अस्माभिः यत्किञ्चित् अपि भोग्यते तत् त्यागपूर्वकं भोगः करणीयं, न लोभेन करणीयं। पुनश्च कर्तव्यकर्मसु आसक्तिः। कर्तव्यकर्मसु आसक्ति किन्तु फलत्यागः। फलस्य उपरि आसक्ति न भवतु इति उपदेशः अस्मिन् मन्त्रः दीयते। पुनश्च अविद्या विद्यायोः समन्वयः अस्मिन् मन्त्रे दृश्यते। पुनश्च अन्यस्मिन् एकमन्त्रे कुर्वन्ने वेह कर्मणि जिजीविषेशं समा एवं त्वयि नान्यथे तो अस्ति न कर्म लिप्यते नरेः। अस्मिन् मन्त्रे कर्म योगः इत्यस्य वर्णनः दृश्यते। कर्तव्य बुद्ध्याः फलत्यागेन यः कर्म करोति स एव मुक्ति मार्गे गच्छति। निष्क्रियत्वं वा केवलं संन्यासः न समाधानम् अपितु कर्मयोगः एव जीवनस्य साधनम् इति अस्मिन् मन्त्रस्य आशयः। पुनश्च अज्ञानस्य निन्दा। अस्मिन् उपनिषदे अज्ञानस्य निन्दा विषये वर्णिताः सन्ति। एकं मन्त्रं वर्तते असूर्या नामते लोका अन्धेन तमसा वृतः तांस्ते प्रत्याभिगच्छन्ति ये के च आत्मनो जनाः। एषः मन्त्रः मानवजनानाम् अज्ञानम् अथवा अविद्यां निन्दति। ये केवलं बाह्यदृष्ट्या जगत् पश्यन्ति, आत्मा अस्मिन् तत्त्वं न जानन्ति, ते अन्धतमम् असि अर्थात् अज्ञानसरेः आवृताः सन्ति। एते लोके मृत्युपर्यन्तं दुःखं भोगन्ति। आत्मजनविहीनः व्यक्ति आत्महन्ता इति अस्मिन् मन्त्रे उपनिषदिः निदर्शयति। पुनश्च विद्यां च यस्तं वेद उभयं सः अविद्यया मृत्युं त्यक्त्वा विद्यया अमृतम् अश्नुते। अस्मिन् मन्त्रे विद्या अविद्यायाः समन्वयः वर्णितम् अस्ति। उपनिषदे सर्वासु उपनिषत्सु प्रमुखतया विद्या अविद्यायाः समन्वयः दृश्यते। अविद्या किं कर्म
संसारोपासना प्राणिपालनम, विद्या भवति ब्रह्मज्ञान मोक्षमार्ग आत्मदर्शनम, कर्म साधना एव जीवन रक्षा, ज्ञान साधना मोक्ष प्राप्ति। तर्हि सत्य सत्साधनयोः समन्वयः जीवनस्य सारः वर्तते इति अस्मिन् मन्त्रस्य आशयः। पुनश्च अन्यस्मिन् एक मन्त्रे सूर्योपासना, सूर्यस्य उपासना विषये वर्णितं वर्तते। हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं तत्त्वं पुषन् अपावृणु सत्यधर्माय दुष्टये। सूर्यः ब्रह्मस्वरूपस्य प्रतीकः। हिरण्मयपात्रेण आवृतं सत्यदर्शनम् अज्ञानेन बाधितम्। साधकः प्रार्थयति, हे पुषन् तस्य आवरणं हरणं कुरु। तत् अर्थात अस्मिन् मंत्रे उपासनायाः उपदेशः। कस्य उपासनायाः? नित्य सूर्यस्य उपासना, अज्ञान आत्मज्ञान दर्शनाय सूर्य उपासना इति उपदेशः अस्मिन् मंत्रे। अस्मिन् उपनिषदे प्रसिद्धाः प्रार्थना विषये वर्णिताः सन्ति। अग्ने नय सुपथारये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मन् जुहुराणमेनो भूयिष्ठं ते नमोक्ति विदेम। अग्निः जीवन मार्गस्य संरक्षकः। अग्निः अस्माभिः यत् क्रियते तत् देवान् नेति। अतः साधकः प्रार्थयति, हे अग्ने अस्मान् सुपथानयः पापानि निवारयत्। उद्देश्यः धर्म मार्गे प्रतिष्ठा, मोक्ष मार्गे सहाय्यं कुरु। अस्मिन् मंत्रे साक्षात् प्रार्थना ईश्वर स्मरणस्य अभ्यासः इति विषये उपदेशः ददाति। अंतिमे अस्मिन् उपनिषदे शांति मंत्रः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अर्थात अस्मिन् शांति मंत्रे ब्रह्म किं पूर्णं जगदपि पूर्णं पूर्णात् पूर्णं गृहीत्वापि ब्रह्म एव शेषम्। अस्मिन् मंत्रे अयमेव शिक्षा यत् सर्वत्र पूर्णता समग्र तत्त्वं शान्तिः एव। अतः अस्मिन् उपनिषदस्य केचन प्रमुखाः मंत्राः वयं चर्चा कृतं। किम् आशयं वर्तते, अस्य उपनिषदस्य किं सारतत्त्वं वर्तते तत् किञ्चित् संक्षिप्तेन। ईशावास्योपनिषत् मानवजीवनस्य कर्म ज्ञान उपासना च इत्यत्र समन्वयः उपदेशयति। सर्वं जगत् ईश्वर व्याप्तित्वेन व्याप्यते। अतः प्रत्येक कर्म ईश्वर समर्पितः स्यात्। मनुष्यः कर्म अनिवार्यं कुर्वन् तदुपरि फलत्यागेन आसक्तिः रहितः भवेत्। आत्मज्ञानं मोक्षसाधनस्य मूलं। तत्र उपासना विशेषतः सूर्योपासना महत्वपूर्णा वर्तते। अविद्या संसार रक्षणाय कर्मोपासना साधते। विद्यया मोक्षं प्राप्यते। शरीरं क्षणभंगुरम् आत्मा अमृतः। अतः मृत्युपूर्वं कृतकर्म स्मरणं परमं साधनम्। उपनिषत् अन्ते शांति मंत्रेण सर्वत्र पूर्णता ब्रह्मैक दर्शनं च प्रदर्शयति। एषः उपनिषत् स्पष्टं प्रतिपादयति यत् जीवन मार्गे कर्म ज्ञान उपासनायाः समन्वयः अनिवार्य एवं त्यागपूर्वकं कर्तव्य कर्म एव मोक्ष साधनायाः उपायः इति वयम् अद्य ईशावास्योपनिषदस्य किञ्चित् सारतत्त्वं चर्चितं। धन्यवादः।